गणेशपुराणम् उपासनाखंड षट्षष्टितमोऽध्यायः। विरोचना त्रिशिराभ्यां प्रदत्तयार्वया गजाननस्य तृप्तिः। कौंडिन्य उवाच धरामात्रा सनोतौ नभप्रावार संयुतैः दिगंबरो सर्वधातु संस्पर्शवर्जितावुभौ अयाचित भुजौ नित्यं जलेनैवाखिला क्रियाः द्विजरूपधरो पश्येत् कुर्वाणौ सत्त्वशुद्धये गृहं च माक्षिकापुञ्जैर्मशक्कैरभितो वृतं मूर्तिं च गणनाथस्य पूजितां पुष्पपल्लवैः अनन्यभक्त्या ताभ्यां च तत्पराभ्यां ददर्शसः तावूचे श्रूयतां वाक्यं यन्मया प्रोच्यते नयोः मिथिलाधिपते कीर्ति श्रुत्वाहं क्षुधितो भृशं तृप्तिकामसमायातो न सतृप्तिं समाकरोत् कर्मणा दाम्भिकेनैव सत्वं न परिरक्ष्यते मम तृप्तिकरं किञ्चित् गृहे चेदस्ति दीयता। दंपती उचतुः चक्रवर्ती नृपो योऽसौ तेन तृप्तिर्न ते कृता आवाभ्यां तु दरिद्राभ्यां किदेयं तृप्तिकारकम् नदी नद जलैरब्धैरसंख्यैर्यो न पूर्यते बिन्दुमात्रेण पयसा सक्कतं पूर्यते वद। द्विज उवाच भक्त्या दत्तं स्वल्पमपि बहुतृप्तिकरं मम अभक्त्या वा तदम्भेन बहु दत्तं वृथा भवेत्। तावूचतुः आवयोर्न गृहे किञ्चित् चपतस्ते द्विजोत्तम पूजायै गणनाथस्य प्रातर्दूर्वाङ्कुराहृतः पूजितो गणनाथस्तैस्तत एको वशिष्यते। द्विज उवाच भक्त्या दत्तस एकोऽपि तृप्तये स्यात् प्रदीयता। कौंडिन्य उवाच विरोचना ददौ तस्मै श्रुत्वा वाक्यं तदीरितम् एकं दूर्वाङ्कुरं भक्त्या तेन तृप्तोऽभवद्विजः शाल्यन्नं पायसान्नं च नानापक्वान्नमेव च व्यञ्जनानि च सर्वाणि लेह्य चोष्यान्यनेकधा। विरोचना दधो कल्प्य तस्मिन् दूर्वाङ्कुरे च तं गृहीत्वा ब्राह्मणस्तं तु बभक्ष परया मुदा। तस्मिन् दूर्वाङ्कुरे भक्त्या दत्ते तेनाथ भक्तितः प्रशशाम द्विजस्यास्य तत्क्षणात् जठराणलः तृप्तिश्च परमातेन प्राप्ता तत्क्षणमात्रतः आलिलिङ्ग त्रिशिरसं तृप्तो हर्षाद्विजस्तदा तत्याज कुत्सितं रूपं प्रकटोऽभूद्गजाननः चतुर्भुजोरविन्दाक्षः शुण्डादण्डविराजितः कमलं परशुं मालां दन्तं करतलैर्दधत् महार्हमुकुटो राजत् यर्णकुण्डलमण्डितः दिव्यवस्त्रपरिधानो दिव्यगन्धानुलेपनः उवाच तौ प्रसन्नात्मा दम्पती स गजाननः वृणीतं तं भरं शीघ्रं मनसा यमिच्छतः तावूचतुः
जन्मनि यत्र नौ स्यातां तत्र ते दृढभक्तिता मुक्तिर्वा दीयतां देव दुस्तरात् भवसागरात् न चावां चित्तयोरन्यरपेक्षितमी भानन कौण्डिन्यवाच इति तद्वाक्यमाकर्ण्य तथेत्युक्त्वा गजाननः पुनरालिङ्ग्य दधे भक्तं त्रिशिरसम्मुदा एतस्मात् कारणाद्दूर्वा भारोऽस्मै दीयते मया असङ्ख्यभक्षणाद्यो न तृप्तिं देव समाययो दूर्वाङ्कुरेण चैकेन सतृप्तिं परमां यया इति ते कथितः सम्यक् आश्रये महिमाशुभः दूर्वासमर्पणभवः श्रवणात् सर्वकामदः इतिहासमिमं भक्त्या शृणुते श्रावये च यः स पुत्रधनकामाड्यः परत्रेह च मोदते गजानने लभेद्भक्तिं निष्कामो मुक्तिमाप्नुयात् गणौचः श्रुत्वापि तमितिहासमाश्रय संशयं पुनः प्रपेदे हृदि तं ज्ञात्वा कौण्डिन्य पुनरब्रवीत् आश्रये शृणु मे वाक्यं संशयस्यापनुत्तये यद्ब्रवीमि हृदिस्तस्य मया ज्ञातस्य तेन घे एकं दूर्वाङ्कुरं गृह्य गच्छ शीघ्रं बेढौजसम् वदाशीर्वचनं पूर्वं पश्चाद्याचस्व काञ्चनं दूर्वाङ्कुरेण तुलितं गृहीत्वा सदीहानय न न्यूनं नाधिकं ग्राह्यं तस्य भाराच्छोभानने गणावोचुः इति वाणीं तस्य श्रुत्वा गृहीत्वैकं तदाश्रय दूर्वाङ्कुरं ययौ शक्रं भर्तुर्वाक्यपरायणा दूर्वाङ्कुरं ययौ शक्रं भर्तुर्वाक्यपरायणा इति श्रीगणेशपुराण उपासनाखण्डे षष्ठीतमोऽध्यायः।